ऊर्ध्व ऊषुणः सुनः न ऊदये ऊदये तिष्ठा देवः देवो न सविता सवितेति सविता ऊर्ध्वो वाजस्य सरिता सरिता यदञ्जिभिः अञ्जिभिर्वाघद्भिः अञ्जिभिरित्यञ्जिभिः वाघद्भिर्विह्वयामहे वाघद्भिरिति वाघद्भिः विह्वयामः इति विह्वयामहे स जातः जातो गर्भः गर्भो असि असि रोदस्योरग्नेः अग्ने चारुः चारुर्विभृतः विभृत ओषधीषु विभृत इति विभृतः ओषधीष्विद्योषधीषु चित्रः शिशुः शिशुः परितमागुंसि तमागस्यक्तः अक्तः प्रमातृभ्यः मातृभ्यो अधि मातृभ्य इति मातृभ्यः अधिकनिक्रदत् कनिक्रदद्गाः गा इति गाः स्थिरो भव वीड्वङ्गः वीड्वङ्ग आशुः वीड्वङ्ग इति वीडो अङ्गः आशुर्भव वाजी वाज्यर्वन् अर्वन्नित्यर्वन् पृथुर्भव भव सुषदः सुषदस्त्रम् सुषद इति सुषदः त्वमग्नेः अग्नेः पुरीषवाहनः पुरीषवाहन इति पुरीषवाहनः शिवो भव प्रजाभ्यः प्रजाभ्यो मानुषेभ्यः प्रजाभ्य इति प्रजाभ्यः मानुषेभ्यस्त्वम् त्वमङ्गिरः अङ्गिर इत्यङ्गिरः माद्यावा पृथिवी द्यावा पृथिवी अभि द्यावा पृथिवी द्यावा पृथिवी अभिशोषुचः शोषुचो मान्तरिक्षम् अन्तरिक्षम् मा वनस्पतीन् वनस्पतीनिति वनस्पतीन् प्रैतो एतु वाजी वाजी कनिक्रदत् कनिक्रदन्नानदत् नानदद्रासभः रासभः पत्वा पत्वेति पत्वा भरन्नग्निम् अग्निम् पुरेष्यम् पुरेष्यम् मा पादि पाद्यायुषः आयुषः पुरा पुरेति पुरा रासभो वाङ्कनिक्रदत् कनिक्रदत् सुयुक्तः सुयुक्तो वृषणा सुयुक्त इति सुयुक्तः वृषणा रथे रथ इति रथे सवाम् वामग्निम् अग्निम् पुरेष्यम् पुरेष्यमाशुः आशुर्दूतः दूतो वहात् वहादितः इत इतीतः वृषाग्निम् अग्निम् वृषणम् वृषणम् अपाम् गर्भम् गर्भकम् समुद्रियम् समुद्रियमिति समुद्रियम् अग्नः आयाहि याहि वीतये वीतय ऋतम् ऋतकम् सत्यम् सत्यमिति सत्यम् ओषधयः प्रतिगृह्णीता गृह्णीताग्निम् अग्निमेतम् एतमाशिवम् शिवमायन्तम् आयन्तमभि आयन्तमित्यायन्तम् अभ्यत्र अत्र युष्मान् युष्मानिति युष्मान् व्यस्यन् विश्वाः यस्यन्निति विहस्यन् विश्वारराजीः अमतीरराजीः
अराजीर्निषीदन् निषीदन्नः निषीदन्निति निषीदन् नो अपदुर्मतिम् दुर्मतिगुं हनते दुर्मतिमिति दुःमतिम् हनदिति हनते ओषधयः प्रतिगोदध्वम् मोदध्वमेनम् एनम् पुष्पावतीः पुष्पावतीः सुविप्पलाः पुष्पावतीरिति पुष्पावतीः सुपिप्पला इति सुपिप्पलाः अयम् वः वो गर्भः गर्भऋत्वियः ऋत्वियः प्रत्रम् प्रत्रगुं सधस्थम् सधस्थमा सधस्थमिति सधास्थम् आसदत् असददित्यसदत् विपाजसा पाजसा पृथुना पृथुना शोषुचानः शोषुचानो बाधस्व बाधस्व द्विषः द्विषो रक्षसः रक्षसो अमीवाः अमीवा इत्यमीवाः सुशर्मणो बृहतः सुशर्मण इति सुशर्मणः बृहतः शर्मणि शर्मणि स्यामग्नेः अग्नेरहम् अहगुं सुहवस्य सुहवस्य प्रणीतौ सुहवस्येति सुहवस्य प्रणीताविधि प्रानीतौ आपो हि हिष्ठ स्थामयो भुवः मयो भुवस्ताः मयो भुव इति मयः भुवः तानः न ऊर्जे ऊर्जे दधातन दधातनेति दधातन महेरणाय रणाय चक्षसे चक्षस इति चक्षसे यो वः शिवतमः शिवतमो रसः शिवतम इति शिवतमः रसस्तस्य तस्य भाजयत भाजयतेह इह नः न इति नः उषतीरिव इव मातरः मातर इति मातरः तस्मारम् अरङ्गमाम गमामवः वो यस्य क्षयाय क्षयाय जिन्वथ जिन्वथेति जिन्वथ आपो जनयथ जनयथा च नः न इति नः मित्रः सकुंसृज्य पृथिवीम् सकुंसृज्येति संसृज्य पृथिवीम् भूमिम् भूमिम् च ज्योतिषा ज्योतिषा सह सहेति सह सुजातम् जातवेदसम् सुजातमिति सुजातम् जातवेदसमग्निम् जातवेदसमिति जातावेदसम् अग्निम् वैश्वानरम् वैश्वानरम् विभुम् विभुमिति विभुम् अयक्ष्मायत्वा त्वासम् सगुं सृजामि सृजामि प्रजाभ्यः प्रजाभ्य इति प्राजाभ्यः विश्वे त्वा देवाः देवा वैश्वानराः वैश्वानराः सर्वं सृजन्तो सृजन्वानुष्टुभेन आनुष्टुभेन छन्दसा आनुष्टुभेनेर्यानोस्तुभेन छन्दसाङ्गिरस्वत् अङ्गिरस्वदित्यङ्गिरस्वत् रुद्राः संभृत्य पृथिवीम् संभृत्येति संभृत्य पृथिवीम् बृहत् बृहज्योतिः ज्योतिः समीधिरे ईधिर इतीधिरे तेषाम् भानुः भानुरजस्रः अजस्र इच्छुक्रः शुक्रो देवेषु देवेषु रोचते रोचत इति रोचते सगं सृष्टाम् वसुभिः सगं सृष्टामिति संसृष्टाम् वसुभिरुद्रैः वसुभिरिति वसुभिः रुद्रैर्धीरैः धीरैः कर्मण्याम् कर्मण्याम् मृदम् मृदमिति मृदम् हस्ताभ्याम् मृद्वीम् मृद्वीम् कृत्वा कृत्वा सिनीवाली करोतु करोतु तामिति ताम् सिनीवाली सुखभर्ता
सुखपर्दा सुगुरीरा सुखपर्देति सुखपर्दा सुगुरीरा स्वौपशा सुगुरीरेति सुगुरीरा स्वौपशेति सु औपशा साधुभ्यम् तुभ्यमदिते अदिते महे महा ओम् मुखान् दधातु दधातु हस्तयोः हस्तयोरिति हस्तयोः मुखान् करोतु करोतु शक्या शक्या बाहुभ्याम् बाहुभ्यामदितिः बाहुभ्यामिति बाहुभ्याम् अदितिर्धिया धियेति धिया माता पुत्रम् पुत्रम् यथा यथोपस्थे उपस्थयसा उपस्थयित्युपास्थे साग्निम् अग्निम् बिभर्तु बिभर्तु गर्भे गर्भा एत्या मखस्य शिरः शिरोऽसि असि यज्ञस्य पदे पदे स्थः पदे इति पदे स्थ इति स्थः वसवस्त्वा त्वा कृण्वन्तु कृण्वन्तु गायत्रेण गायत्रेण छन्दसा छन्दसाङ्गिरस्वत् अङ्गिरस्वत्पृथिवी पृथिव्यसि असि रुद्राः रुद्रास्वा त्वा कृण्वन्तु कृण्वन्तु त्रैष्टुभेन त्रैष्टुभेन छन्दसा छन्दसाङ्गिरस्वत् अङ्गिरस्वदन्तरिक्षम् अन्तरिक्षमसि अस्यादित्याः आदित्यास्त्वा त्वा कृण्वन्तु कृण्वन्तु जागतेन जागतेन छन्दसा छन्दसाङ्गिरस्वत् अङ्गिरस्वद्योः द्यौरसि असि विश्वे विश्वे त्वा त्वा देवाः देवा वैश्वानराः वैश्वानराः कृण्वन्तु कृण्वन्त्वानुष्टुभेन आनुष्टुभेन छन्दसा आनुष्टुभेनेत्यानोस्तुभेन छन्दसाङ्गिरस्वत् अङ्गिरस्वद्दिशः दिशोऽसि असि ध्रुवः ध्रुवासि असि धारय धारयामयि मयि प्रजाम् प्रजागम् रायः प्रजामिति प्राजाम् रायस्पोषम् पोषम् गौपत्यम् गौपत्यगम् सुवीर्यम् सुवीर्यगम् सजातान् सुवीर्यमिति सुवीर्यम् सजातान् यजमानाय सजातानिति सा जातान् यजमानायादित्यै आदित्यै रास्ना रास्नासि अस्यदितिः अदितिस्ते ते बिलम् बिलम् गृह्णातु गृह्णातु पाङ्क्तेन पाङ्क्तेन छन्दसा छन्दसाङ्गिरस्वत् अङ्गिरस्वदित्यङ्गिरस्वत् वसवायसा सा महीम् महीमुखाम् मुखाम् मृण्मयी मृण्मयीम् योनिम् मृण्मयीमिति मृतमयी योनिमग्नये अग्नय इत्यग्नये ताम् पुत्रेभ्यः पुत्रेभ्यः प्रायच्छत् अयच्छददितिः अदितिः श्रवयान् श्रवयानिति इति वसवस्त्वा त्वा धूपयन्तु धूपयन्तु गायत्रेण गायत्रेण छन्दसा छन्दसाङ्गिरस्वत् अङ्गिरस्वद्रुद्राः रुद्रास्त्वा त्वा धूपयन्तु धूपयन्तु त्रैष्टुभेन त्रैष्टुभेन छन्दसा छन्दसाङ्गिरस्वत् अङ्गिरस्वदादित्याः आदित्यास्त्वा त्वा धूपयन्तु धूपयन्तु जागतेन जागतेन छन्दसा छन्दसाङ्गिरस्वत् अङ्गिरस्वद्विश्वे विश्वे त्वा त्वा देवाः देवा वैश्वानराः वैश्वानरा धूपयन्तु धूपयन्त्वानुष्टुभेन
आनुष्टुभेन छन्दसा आनुष्टुभेनेत्यानोस्तुभेन छन्दसाङ्गिरस्वत् अङ्गिरस्वदिन्द्रः इन्द्रस्त्वा त्वा धूपयतु धूपयद्वङ्गिरस्वत् अङ्गिरस्वद्विष्णुः विष्णुस्त्वा त्वा धूपयतु धूपयद्वङ्गिरस्वत् अङ्गिरस्वद्वरुणः वरुणस्त्वा त्वा धूपयतु धूपयद्वङ्गिरस्वत् अङ्गिरस्वददितिः अदितिस्त्वा त्वा देवी देवी विश्वदेव्यावती विश्वदेव्यावती पृथिव्याः विश्वदेव्यावतीति विश्वदेव्यावती पृथिव्याः सधस्थे सधस्थेऽङ्गिरस्वत् सधस्थ इति सधास्थे अङ्गिरस्वत्खनतु खनत्ववट अवट देवानाम् देवानाम् त्वा पत्नीः पत्नीर्देवीः देवीर्विश्वदेव्यावतीः विश्वदेव्यावतीः पृथिव्याः विश्वदेव्यावतीरिति विश्वदेव्यावतीः पृथिव्याः सधस्थे सधस्थेऽङ्गिरस्वत् सधस्थ इति सधास्थे अङ्गिरस्वद्दधतु दधतु उखे उखे धिषणाः धिषणास्त्वा त्वा देवीः देवीर्विश्वदेव्यावतीः विश्वदेव्यावतीः पृथिव्याः विश्वदेव्यावतीरिति विश्वदेव्यावतीः पृथिव्याः सधस्थे सधस्थेऽङ्गिरस्वत् सधस्थ इति सधास्थे अङ्गिरस्वदभि अभीन्धताम् इन्धतामुखे उखे घ्नाः घ्नास्त्वा त्वा देवीः देवीर्विश्वदेव्यावतीः विश्वदेव्यावतीः पृथिव्याः विश्वदेव्यावतीरिति विश्वदेव्यावतीः पृथिव्याः सधस्थे सधस्थेऽङ्गिरस्वत् सधस्थ इति सधास्थे अङ्गिरस्वच्छ्रपयन्तु श्रपयन्तुखे उखे वरोत्रयः वरोत्रयो जनयः जनयस्त्वा त्वा देवीः देवीर्विश्वदेव्यावतीः विश्वदेव्यावतीः पृथिव्याः विश्वदेव्यावतीरिति विश्वदेव्यावतीः पृथिव्याः सधस्थे सधस्थेऽङ्गिरस्वत् सधस्थ इति सधास्थे अङ्गिरस्वत्पचन्तु पचन्तुखे उख इत्युखे मित्रैताम् एतामुखाम् उखाम् पच पचैषा एषा मा भेदी भेदीति भेदी एतान्ते ते परिददामि ददाम्यभिद्यै अभिद्या इत्यभिद्यै अभीमाम् इमाम् महिनाम् महिनादिवम् दिवम् मित्रः मित्रो बभूव बभूव सप्रथाः सप्रथा इति सा प्रथाः उत श्रवसा श्रवसा पृथिवीम् पृथिवीमिति पृथिवीम् मित्रस्य चर्षणीधृतः चर्षणीधृतः श्रवः चर्षणीधृत इति चर्षणीधृतः श्रवो देवस्य देवस्य सानसिम् सानसिमिति सानसिम् द्युम्नम् चित्रश्रवस्तमम् चित्रश्रवस्तममिति चित्रश्रवः तमम् देवस्त्वा त्वा सविता सवितोत् उद्वपतु वपतु सुपाणिः सुपाणिः स्वङ्गुरिः सुपाणिरिति सुपाणिः स्वङ्गुरिरिति सु अङ्गुरिः सुबाहुरुत सुबाहुरिति सुबाहुः उत शक्त्या शक्त्येति शक्त्या अपद्यमाना पृथिवी पृथिव्याशाः आशादिशः दिशा आवृण प्रणेति वृण उत्तिष्ठ तिष्ठ बृहति बृहति भव भवोर्ध्वा ऊर्ध्वा तिष्ठ तिष्ठ ध्रुवा ध्रुवा त्वम्
त्वमिति त्वम् वसवस्त्वा त्वा आच्छन्दन्तु छन्दन्तु गायत्रेण छन्दसा छन्दसाङ्गिरस्वत् अंगिरस्वद्रुद्राः रुद्रास्त्वा त्वा आच्छन्दन्तु छन्दन्तु त्रैष्टुभेन छन्दसा छन्दसाङ्गिरस्वत् अंगिरस्वदादित्याः आदित्यास्त्वा त्वा आच्छन्दन्तु छन्दन्तु जागतेन छन्दसा छन्दसाङ्गिरस्वत् अंगिरस्वद्विश्वे विश्वे त्वा देवाः देवा वैश्वानरा आच्छन्दन्तु छन्दन्त्वानुष्टुभेन छन्दसा आनुष्टुभेनेत्यानोस्तुभेन छन्दसाङ्गिरस्वत् अंगिरस्वदित्यङ्गिरस्वत् समास्त्वा त्वाग्ने अग्नऋतवः ऋतवो वर्धयन्तु संवत्सराः संवत्सरा ऋषयः संवत्सरा इति संवत्सराः ऋषयो यानि सत्येति सत्या दिव्येन दीदिः रोचनेन विश्वा भाहि प्रदिशः पृथिव्याः प्रदिश इति प्रादिशः पृथिव्या इति पृथिव्याः सञ्च चेध्यस्व अग्ने प्रच बोधयैनम् एनमुद उच्च च तिष्ठ महते सौभगायेति सौभगाय मा च रिषदुपसत्ता ते उपसत्तेत्युपसत्ता ते ब्रह्माणश्चे ते यशसः सन्तु मान्ये अन्यैत्यन्ये त्वामग्ने वृणते ब्राह्मणा इमे शिवो अग्ने संवरणे भव संवरण इति संवरणे भव न इति नः सपत्नः नः सपत्रहेति सपत्नाः नो अभिमातिचिदित्यभिमातिचित् च स्वे गये जागृह्य प्रयुच्छन् अप्रयुच्छन्नित्यप्रयुच्छन् इहैव एवाग्ने धारया रयिम् मा त्वानि पूर्वचितो निकारिणः पूर्वचित इति पूर्वचितः निकारिण इति निकारिणः क्षत्रमग्ने सुयममस्तु सुयममिति सुयमम् अस्तु तुभ्यमुपसत्ता उपसत्तेत्युपसत्ता वर्धतान्ते ते अनिष्टृत इत्यनिष्टृतः क्षत्रेणाग्ने स्वायुः स्वायुरिति आयुः सकं रभस्व मित्रेणाग्ने मित्रधेये गतस्व मित्रधेय इति मित्रधेये हितस्वेति गतस्व सजातानाम् मध्यमस्थाः सजातानामिति सा जातानाम् मध्यमस्था इति मध्यमास्थाः एधिराज्ञाम्
राज्ञामग्ने अग्ने विहव्यः विहव्यो दीदिः विहव्य इति विहव्यः दीदिः इहेदीह अधिनिहः निहो अधि अधिसृतः सृधोऽयि अद्यचित्तिम् अचित्तिमदि अद्यरागिम् अरागिमग्ने अग्ने इत्यग्ने विश्वाहि ह्यग्ने अग्ने दुरिता दुरिता सहस्वा दुरितेति दुहिता सहस्वाथ अथास्मभ्यम् अस्मभ्यगो सह वीराम् अस्मभ्यमित्यस्माभ्यम् सह वीरागुं रयिम् सह वीरामिति सह वीराम् रयिन्दाः दायिदाः अनाधृष्यो जातवेदाः अनाधृष्य इत्यनाधृष्यः जातवेदा अनिष्कृतः जातवेदा इति जातवेदाः अनिष्कृतो विराट् विराडग्ने विराडिति विराट् अग्ने क्षत्रभृत् क्षत्रभृद्दीदिः क्षत्रभृदिति क्षत्रभृत् दीदिः इहेदीह विश्वा आशाः आशाः प्रपञ्चन् प्रपञ्चन् मानुषीः प्रपञ्चन्निति प्रपञ्चन् मानुषेर्भ्यः भ्यः शिवाभिः शिवाभिरद्य अद्य परिपाहि पाहिनः नो वृधे वृथ इति वृधे बृहस्पते सवितः सवितर्बोधय बोधयैनम् येन गुंसगुंषितम् सगुंषितम् चित् सगुंषितमिति संशितम् चित्सन्तरा सन्तरा गुंसम् सन्तरामिति सन्तराम् सगुंशिशाधि शिशाधीति शिशाधि वर्धयैनम् एनम् महते महते सौभगाय सौभगाय विश्वे एनमनो अनुमदन्तु मदन्तु देवाः देवा इति देवाः अमुत्र भूयादथ अमुत्र भूयादित्यमुत्र भूयात् अथ यत् यद्यमस्य यमस्य बृहस्पते बृहस्पते अभिषस्तेरमुञ्चः अभिषस्तेरित्यभिषस्तेः अमुञ्च इत्यमुञ्चः प्रत्यौहताम् औहतामश्विना अश्विना भृत्यम् भृत्यमस्मात् अस्माद्देवानाम् देवानामग्ने अग्ने भिषजा भिषजा शचीभिः शचीभिरिति शचीभिः उद्वयम् वयम् तमसः तमसस्परि परिपश्यन्तः पश्यन्तो ज्योतिः ज्योतिरुत्तरम् उत्तरमित्युत्तरम् देवम् देवत्रा देवत्रा सूर्यम् देवत्रेति देवत्रा सूर्यमगन्ध अगन्धज्योतिः ज्योतिरुत्तमम् उत्तममित्युत्तमम् या दिव्या आपः पयसा सम्बभूवुः या अन्तरिक्ष उत पार्थिवीर्याः या सामषाढा अनुयन्ति कामम् तान आपश्यग्यस्य न भवन्तो याश्च गोप्या याश्च नाद्याः समुद्र्याः याश्च वैशन्तिरुदप्रासचीर्याः या सामषाढा मधुभक्षयन्ति तान आपश्यग्यस्यो न भवन्तु श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः ओम्।